ओम वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओम नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमो वंशर्षिभ्यो नमो महद्भ्यो नमो गुरुभ्यः। समेषां अस्यां व्याकरणस्य कक्षायां हार्दं स्वागतं व्याहरामि। तत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यत्र प्रातिपदिकार्थ इत्यनेन किं विवक्षितम् इत्यत्र चर्चा जायमाना आसीत्। तत्र पश्यन्तु, पञ्चकं प्रातिपदिकार्थः इति मुख्यः पक्षः इति अस्ति। तत्र सर्वेपि पक्षाः शास्त्रे निरूपिताः कथमिति पूर्वमेव प्रतिपादितम् आसीत्। इदमपि प्रातिपदिकार्थ इत्यस्मिन् विषये दीक्षितस्य अभिप्रायः कः, नागेशः अभिप्रायश्च कः इति पूर्वमेव उक्तम्। तत्र नियतोपस्थितिकः प्रातिपदिकार्थः इति दीक्षितस्य मतम्। दीक्षितेन तावत् लिङ्गादिग्रहणं कृतम्। इदानीं त्रिकं प्रातिपदिकार्थः अथवा चतुष्कं प्रातिपदिकार्थः पञ्चकम् इति वा पक्षे लिङ्गादीनां ग्रहणं व्यर्थम्। अतः तत्र नियतोपस्थितिकः प्रातिपदिकार्थः इति तत्र पारिभाषिकमेव विवक्षितम् इति दीक्षितस्य अभिप्रायः अस्ति। अतः दीक्षितेन एवं व्याख्यानं कृतमासीत्। अतः परीक्षायां प्रश्नः स्यात् दीक्षितस्य मतिसिद्धान्तः कः इति नियतोपस्थितिकः प्रातिपदिकार्थः। तत्र उदाहरणम् अलिङ्गाः अव्ययशब्दाः उच्चैः नीचैः इत्यादि। तथैव नियतलिङ्गाः कृष्णः श्रीः ज्ञानम् इति। किञ्च अत्र कृष्ण इत्यनेन वासुदेवः इत्येव विवक्षितः इत्यपि उक्तम्। परन्तु नागेशभट्टानाम् अभिप्रायः कः इति चेत् तदुक्तं। नागेशः नियतोपस्थितिकस्य प्रातिपदिकार्थत्वे अप्रसिद्धार्थकल्पना विहिता भवति इति लिङ्गादिग्रहणानुरोधेन स्थितं द्विकं प्रातिपदिकार्थः इत्येव कल्पनं ज्यायः। तथा च द्विकं प्रातिपदिकार्थः इति नागेशभट्टानाम् अभिप्रायः वर्तते। द्विकम् इत्युक्ते निमित्तं तदाश्रयव्यक्तिश्च इति। तथा च तेषां मते उदाहरणम् अलिङ्गाः अव्ययशब्दाः तथैव लिङ्गप्रवृत्तिनिमित्तकाः पुमान् स्त्री नपुंसकम् इति उदाहरणम्। इदानीं प्रश्नः स्यात्, कृष्णः श्रीः ज्ञानम् इति कस्य उदाहरणम्? अत्र एवमस्ति। अत्र दीक्षितस्य मते कृष्णः श्रीः ज्ञानम् इति प्रातिपदिकार्थे इत्यस्य उदाहरणं तदुक्तं नियतोपस्थितिकः प्रातिपदिकार्थः इत्यादि। परन्तु नागेशभट्टानां मते कृष्णः श्रीः ज्ञानम् इति तावत् लिङ्गमात्राधिक्ये इत्यस्य उदाहरणं भवति। यतोहि तत्र लिङ्गस्य भानम् अस्त्येव इति कृत्वा, यथा तटः तटी तटम् इत्यत्र दीक्षितेन लिङ्गमात्राधिक्ये प्रथमा इत्युच्यते। नागेशभट्टैस्तु ततः तटी तटम् इत्यत्र प्रथमापि लिङ्गमात्राद्याधिक्ये एव, कृष्णः श्रीः ज्ञानम् इत्यत्रापि प्रथमा लिङ्गमात्राद्याधिक्ये एव इत्येव उच्यते। पश्यन्तु तत्र भवन्तः। एवं दीक्षितस्य मते किमासीत्? ततः तटीतटम् इति। ततः तटीतटम् इति लिङ्गमात्राधिक्यस्य उदाहरणम् इति चेत् तत्र तट इति केवले उच्चारिते तत्र लिङ्गस्य नियमेन उपस्थितिः नास्ति। इत्युक्ते लिङ्गस्य उपस्थितिः नास्ति इत्युक्ते तत्तत् लिङ्गव्यक्तेः उपस्थितिः नास्ति इति अभिप्रायः। किमपि लिङ्गं तु तत्र भवत्येव, परन्तु तत्र पुल्लिङ्गमेव इति वा अथवा स्त्रीलिङ्गमेव आहुस्त्वे नपुंसकलिङ्गमेव इति न ज्ञायते। अतः अर्थस्य नियमितरूपेण लिङ्गरूपस्य अर्थस्य नियमितरूपेण उपस्थितिर्नास्ति इति कृत्वा प्रातिपदिकार्थे अत्र प्रथमा न सम्भवति। अतः लिङ्गग्रहणम् इति कृतं। तदुक्तम् अत्र अस्ति। अधस्तात् पश्यन्तु, तटादिशब्दानां प्रत्ययसंविव्याहारे सकललिङ्गबोधकतया। प्रत्ययसंविव्याहारः इत्युक्ते अत्र तत्तत् प्रत्ययसंविव्याहारः। इदानीं तटशब्दे यदा सुप्रत्ययसंविव्याहारः भवति तदानीं तस्य लिङ्गत्वनिर्णयः। यदा तटी इति अस्ति, नीप् उच्यते, तदानीं तु स्त्रीलिङ्गमिति ज्ञानं भवति। तटम् इति तत्र यद्यपि सु इत्येव प्रत्ययः, तस्य स्थाने अमादेशः भवति, परन्तु स्थानिवद्भावेन अमि अपि प्रत्ययत्वम् अस्ति इति कृत्वा अम् इत्यपि प्रत्ययः इति स्वीकृतः। अत्र सु इति प्रत्ययः यदा संविव्याहृतः भवति तदानीं पुल्लिङ्गः इति ज्ञानं जायते। यदा नीप् संविव्याहरः भवति तदानीं स्त्रीलिङ्गः अयं शब्दः इति ज्ञायते। यदा तु अम् इति संविव्याहरः तदानीं नपुंसकत्वम् इति ज्ञायते। तथा च तटादिशब्दानां केवल तट इति उच्चारिते सति लिङ्गस्य बोधः नास्ति, परन्तु तत्तत् प्रत्ययसंविव्याहारे सकललिङ्गबोधकतया
सकललिङ्गबोधकत्वं तदानीम् अस्ति इति नियतोपस्थितिकं नियतोपस्थिति नियतोपस्थितिम् इति न प्रातिपदिकार्थे प्रथमासिद्धिः न किमपि लिङ्गं नियतोपस्थितं स्थितिम् इति न स्थितम् इति भवेत् तथा किमपि लिङ्गं नियमितरूपेण उपस्थितं न भवति इति कृत्वा प्रातिपदिकार्थे प्रथमा निस्सिद्धिति अतः लिङ्गमात्राध्यधिक्यस्य इदमुदाहरणम् इति दीक्षितस्य अभिप्रायः परन्तु नागेशभट्टानां मते किञ्च इदमपि तद् वस्तुतस्तु यद् लिखितमस्ति प्रातिपदिकजन्य इत्यादिकम् इदं पूर्वमेव द्रष्टव्यमासीत् तत्र किं लिखितमस्ति इति पश्यन्तु प्रातिपदिकजन्यनियतोपस्थितिविषयस्य टङ्कणे दोषः भवति क्षन्तव्यः नियतोपस्थितिविषयस्य इति नियतोपस्थितिविषयस्य प्रातिपदिकार्थपदेन ग्रहणे स्वमोर्नपुंसकात् इति शास्त्रप्रामाण्यात् लिङ्गस्यापि प्रातिपदिकार्थतया लिङ्गग्रहणं व्यर्थम् इत्युक्ते इदानीं प्रातिपदिकार्थस्य व्याख्यानं कथं कर्तव्यम् इत्यत्र प्रश्नः किल दीक्षितेन व्याख्यानं कृतं नियतोपस्थितिकः प्रातिपदिकार्थः इति नागेशभट्टैस्तावत् व्याख्यातं द्विकं प्रातिपदिकार्थ इति किं व्याख्यानं सम्यक् किं व्याख्यानमेव ज्यायः इत्यत्र यद्यपि कश्चन हेतुः उक्तः एव परन्तु इदानीं पुनः नागेशभट्टस्य मतमेव पोष्यते इदानीं तत्र उच्यते प्रातिपदिकजन्यनियतोपस्थितिविषयस्य प्रातिपदिकार्थपदेन ग्रहणे समोर्नपुंसकादिति शास्त्रप्रामाण्यलिङ्गस्यापि प्रातिपदिकार्थतया लिङ्गग्रहणं व्यर्थम् एव नियतोपस्थितिकः प्रातिपदिकार्थः इत्युच्यते चेत् लिङ्गमपि प्रातिपदिकार्थं लिङ्गमपि नियमितरूपेण उपतिष्ठते एव कृष्णः इत्यत्र पुंस्त्वं नियमितरूपेण उपस्थिते श्रीः इत्यत्र स्त्रीत्वं नियमितरूपेण उपतिष्ठते ज्ञान इत्यत्रापि नपुंसकत्वमिव नियमितरूपेण उपतिष्ठते इति उक्तम् अतः नियमितरूपेण लिङ्गम् उपतिष्ठते इति कृत्वा लिङ्गस्यापि प्रातिपदिकार्थत्वम् अस्ति किञ्च शास्त्रप्रामाण्यात् उच्यते स्वमोर्नपुंसकादिति पुंसकलिङ्गात् लिङ्गे विद्यमानयोः स्वमोः अमादेशः विधीयते अनेन सूत्रेण तर्हि नपुंसकलिङ्गे विद्यमानत्वम् अस्ति प्रातिपदिकस्य इति कदा यदा प्रातिपदिकार्थस्य लिङ्गमपि अर्थः स्यात् तदानीमेव अतः स्वमोर्नपुंसकात् इति शास्त्रप्रामाण्यात् लिङ्गस्य प्रातिपदिकार्थत्वम् अस्ति इति अवगम्यते तर्हि लिङ्गस्य प्रातिपदिकार्थत्वे सति किं भवति इति चेत् लिङ्गग्रहणं व्यर्थमेव स्यात् नियतोपस्थितिकः प्रातिपदिकार्थे इति व्याख्यानेपि तत्र लिङ्गं प्रातिपदिकार्थे अनन्तर्भावयितुं न शक्यते तत्र अन्तर्भूतमेव स्यात् अतः वस्तुतः द्विकम् इत्येव पक्षः युक्तः वर्तते इति तदुच्यते अत्र प्रातिपदिकजन्यनियतोपस्थितिविषयस्य प्रातिपदिकार्थपदेन ग्रहणे समोर्नपुंसकात् इति शास्त्रप्रामाण्यात् लिङ्गस्यापि प्रातिपदिकार्थतया लिङ्गग्रहणं व्यर्थं तदानीं लिङ्गमपि प्रातिपदिकार्थः एव यतोहि नपुंसकात् विद्यमानयोः स्वमोः या फिर नपुंसकात् विधीयमानयोः स्वमोः अमादेशः इति तर्हि प्रातिपदिकार्थः नपुंसकम् इति भवेत् लिङ्गमपि प्रातिपदिकार्थः भवेत् तदानीमेव एवं निर्देशः सङ्गच्छति तथा च शास्त्रप्रामाण्यात् लिङ्गं प्रातिपदिकार्थः इति निर्धार्यते तर्हि द्विकम् इत्येव पक्षः अत्र लिङ्गग्रहणस्य चारितार्थ्याय स्वीकर्तव्यः भवति अग्रे लिखितमस्ति अत एव स्त्रीत्वस्य प्रातिपदिकार्थत्वादेव स्त्रीत्वे द्योत्ये टाप् इत्येव स्त्रीत्वस्य द्योतकत्वं सङ्गच्छते एवं लिङ्गं यदा प्रातिपदिकार्थः भवति तदानीं स्त्रीत्वे द्योत्ये टाप् इति अजादितश्टाप् इति सूत्रार्थः कथम् उच्यते अजादीनाम् अकारान्तस्य च वाच्यं यत् स्त्रीत्वं तत्र द्योत्ये टाप् स्यादिति स्त्रीत्वे द्योत्ये टाप् प्रत्ययः भवति इति उच्यते द्योत्यत्वं कुतः तत्र इति चेत् वस्तुतस्तु स्त्रीत्वम् इति प्रातिपदिकस्यैव अर्थः प्रातिपदिकार्थः एव सः तथा प्रातिपदिकार्थे एव प्रातिपदिकेनैव स्त्रीत्वमपि अभिधीयते तर्हि अभिधीयते चेत् कुतः चेत् द्योतकस्य च अपेक्षा भवति यदि सर्वत्र यदि एवम् उच्यमाने कुत्र स्त्रीत्वं कुत्र नपुंसकत्वम् इति न ज्ञायते खलु लिङ्गमपि प्रातिपदिकार्थः इति तु अस्ति परन्तु किं लिङ्गम् इति तु द्योतनाय तत्र कश्चन तादृशप्रत्ययसंविहारः अपेक्षितः एव अतः टाप् इति केवलं स्त्रीत्वरूपार्थं द्योतयति इति तस्य वाचकत्वम् इति नाभ्युपगम्यते भाष्येपि एवं सिद्धान्तः अस्ति तस्तु उभयथापि विचारः अस्ति परन्तु तत्र द्योतकत्वम् इत्येव सिद्धान्तः पंचकं प्रातिपदिकार्थः इति प्रमुखः सिद्धान्तः तत्र कुत्र इति कुत्सिते इति सूत्रे इति मन्ये
स्वार्थमभिधाय शब्दो निरपेक्षो द्रव्यमाह समवेतं समवेतस्य च वचने वचनं विभक्तिं लिङ्गं च इति किमपि तत्र कारिका वर्तते। तत्र गत्वा भवन्तः पश्यन्तु, तत्र पूर्वार्धः वर्तते स्वार्थमभिधाय शब्दो निरपेक्षो द्रव्यमाह समवेतम् इति। तत्र पञ्चकं प्रातिपदिकार्थ इति सिद्धान्तः अस्ति। तथा सिद्धान्तवशात् इदानीं लिङ्गादिग्रहणस्य चारितार्थं तदैव यदा द्विकं प्रातिपदिकार्थ इति व्याख्यानं, तथा च द्विकं प्रातिपदिकार्थ इति चेत् कृष्णः श्रीः ज्ञानम् इत्यादितः लिङ्गस्यापि भानं भवति इति कृत्वा प्रातिपदिकार्थे तत्र प्रथमा न सिद्ध्यति। अतः कृष्णः श्रीः ज्ञानम् इत्यपि लिङ्गमात्रात्याधिक्यस्य उदाहरणं। ततः तच्चातम् इति तु अस्त्येव, परन्तु लिङ्गमात्रात्यधिकस्य उदाहरणं। यतो हि तट इत्यनेन लिङ्गं तु भासते बहु, किं लिङ्गम् इति न ज्ञायते इति कृत्वा नियतोपस्थितिकत्वं नास्ति इति उक्तमासीत्। परन्तु लिङ्गमस्ति इति तु वक्तव्यमेव, लिङ्गमेव नास्ति इति तु वक्तुं न शक्यते। अतः तत्र लिङ्गम् अधिकतया भासते इति कृत्वा तत्र द्विकं प्रातिपदिकार्थ इति पक्षे प्रातिपदिकार्थे तत्र प्रथमा इति वक्तुं न शक्यते। इदानीं कृष्ण इत्यत्रैव न शक्यते चेत् तट इत्यत्र कथम्? अतः तटः तट्टि तटम् इत्यपि लिङ्गमात्रे प्रथमा इत्यस्य उदाहरणं, कृष्णश्री ज्ञानम् इत्यपि लिङ्गमात्रे इत्यस्य उदाहरणम् इति अत्र नागेशभट्टानां हृदयं वर्तते। अतः इदम् अवगन्तव्यम्। अनन्तरं परिमाणमात्रे इति अस्ति। परिमाणमात्रे प्रथमा इत्यत्रापि महान् भेदः अस्ति दीक्षित नागेशयोर्मध्ये। तत्र दीक्षिताभिप्रायः कः इति द्रोणोभ्रीः तत्र उदाहरणम् इति उक्तम्। द्रोणोभ्रीः इति दीक्षितस्य मध्ये उदाहरणं, नागेशभट्टानां मध्ये तु केवलं द्रोणः इति उदाहरणं। तर्हि इदं तु पश्यन्तु, दीक्षितमध्ये इदानीं द्रोणः इति केवलम् इति तु प्रातिपदिकार्थस्य उदाहरणं भवति, परन्तु नागेशमध्ये तु द्रोणः इति परिमाणमात्रे इत्यस्य उदाहरणम् इति अस्ति। इदानीं सर्वप्रथमं दीक्षितस्य मतं पश्यामः। तत्र परिमाणमात्रे प्रथमा इति, तथा द्रोणोभ्रीः इत्यत्र तु यद्यपि प्रथमाद्वयम् अस्ति, द्रोणः इत्यत्रापि प्रथमा अस्ति, व्रीः इत्यत्रापि प्रथमा अस्ति, परन्तु अत्र द्रोणशब्दात् या सु वर्तते, या सुविभक्तिः वर्तते, सा परिमाणमात्रे इति। इत्यत्र वर्तमाना तु प्रातिपदिकार्थे एव वर्तते, परन्तु द्रोणशब्दात् या विभक्तिः वर्तते सा परिमाणमात्रे इति वक्तव्यं। कुतः इति चेत् तत्र द्रोणोभ्रीः इति कथं, तत्र कीदृशः शाब्दबोधः? वस्तुतस्तु द्रोणः इत्युक्ते मापनसामग्री, व्रीः इत्युक्ते मेयवस्तु। तर्हि मापकस्य अनन्तरं मेयस्य च भेदः सम्भवति वा? भेदः नास्ति वा? भेदः अस्ति वा? अभेदः न सम्भवति। तर्हि मापनसामग्री भिन्ना, मेयवस्तु भिन्नम्, अतः उभयोर्मध्ये भेदः अस्ति। तर्हि भेदे सति कथं तत्र सामानाधिकरणेन प्रयोगः कृतः? सामानाधिकरणमस्ति खलु, सामानाधिकरणं च एकार्थवाचकत्वमेव, परन्तु अत्र भेदः अस्ति। किञ्च इदानीं नामार्थयोः अभेदेनैव अन्वयः वक्तव्यः इति काचन व्युत्पत्तिर्वर्तते। तर्हि तादृशव्युत्पत्त्यनुरोधेन अत्र द्रोणशब्दार्थस्य व्रीहिशब्दार्थे अभेदेन अन्वयः वक्तव्यः स्यात्, परन्तु अभेदेन अन्वयस्तु बाधितः एव। द्रोणाभिन्नः व्रीहिः न सम्भवति, अत्र साक्षात् भेदः अस्ति इति अवगम्यते। तर्हि कथम् अस्य प्रयोगस्य उपपत्तिः कर्तव्या इति चेत् तत्रैव इदानीं परिमाणमात्रे प्रथमा इति। द्रोणशब्दात् तत्र सुप्रत्ययः वर्तते, या सुप्रत्ययः सा परिमाणमात्रे, तथा च द्रोणरूपं यत् परिमाणम् इति द्रोणः इत्यस्य अर्थः भवति। तत्र द्रोणशब्दस्य द्रोणः अर्थः, तदनन्तर भीतायाः प्रथमायाः परिमाणम् इत्यर्थः। इदानीं प्रकृत्यर्थस्य तथैव सु इति प्रत्ययार्थस्य परिमाणस्य च अभेदेन अन्वयः इति उच्यते, तथा च द्रोणाभिन्नं यत् परिमाणम् इति। अनन्तरं व्रीहिः तावत् परिच्छेद्या, अतः द्रोणाभिन्नं यत् परिमाणं तत् परिच्छेद्या व्रीहिः, एवं रूपेण अत्र शाब्दबोधः परिच्छेद्यभावसम्बन्धेन अन्वयः कर्तव्यः भवति अत्र। तथा च तत्र वस्तुतस्तु अधस्तात् तत् लिखितमस्ति, किमपि पश्यन्तु। मेयव्रीह्यादौ यदा द्रोणादिशब्दानां वृत्तिस्तदा तेषाम् अनेकत्वेन नियतोपस्थितिकत्वाभावेन अप्रातिपदिकार्थत्वात् कर्मव्युत्पत्त्या प्रमेयार्थकं परिमाणग्रहणम् इति।
किञ्चित् शनैः शनैः वक्तव्यं स्यात्। किं भवति इति चेत् कदाचित् मम शैली तथा समीचीना नास्ति। पाठनवेलायां कदाचित् झटित्येव तत्र कथनं क्रियते मया। अस्तु, इदानीं तत्र पश्यन्तु, मे व्रीह्यादौ यदा द्रोणादिशब्दानां वृत्तिः इति। वस्तुतस्तु द्रोणः मापकः, व्रीहिस्तु मेया, परन्तु द्रोणो व्रीहिः इत्यत्र यः सिंहो माणवकः इति उच्यते खलु, तथैव अयं प्रयोगः इति कश्चित् मनुते, कश्चित् मन्यते। तथा मे वर्तते इदानीं द्रोणशब्दः, तथा च मे व्रीह्यादौ यदा द्रोणादिशब्दानां वृत्तिः भवति। इदानीं द्रोणो व्रीहि इत्यत्र तत्र व्रीहो वर्तते। इदानीं द्रोणः धान्यः, द्रोणं धान्यम् इति उच्यमाने धान्ये वृद्धिः भवति। तथा तत्तत् इदानीं तत्तत्पदार्थे वृत्तित्वमस्ति। मे व्रीह्यादौ यदा द्रोणादिशब्दानां वृत्तिः तदा तेषाम् अनेकत्वेन, तर्हि इदानीं द्रोणशब्दार्थाः नानाविधाः सन्ति इति कृत्वा मम मे वृत्तिः, मेयाश्च बहवः सन्ति, व्रीह्यादयः बहवः सन्ति, अतः द्रोणशब्दार्थोऽपि बहवः कृत्वा नियतोपस्थितिकत्वं नास्ति इति तत्र प्रातिपदिकार्थे प्रथमा इति वक्तुं शक्यते। अतः तत्र परिमाणग्रहणं, परिमाणे च कथम् इति चेत् तत्र च कर्मव्युत्पत्त्या प्रमेयार्थकं परिमाणग्रहणं, प्रमेयार्थेऽपि तत्र प्रथमा भवेत् इति। तथा च परिमाणम् इत्युक्ते वस्तुस्तु परिमेयः इत्यर्थः। अत्र कर्मणि अत्र लुट् प्रत्ययः इति वक्तव्यं बाहुलकात्। मेये अत्र सुप्रत्ययः अस्ति। यद्यपि द्रोणरूपं यत् परिमाणम् इति उक्तं, परन्तु वस्तुस्तु अभेदेन अन्वयः वक्तव्यः खलु, अतः तत्र सुप्रत्यये परिमेयरूपार्थे इति वक्तव्यम्। एवमेव तत्र किं कैयटेन एवमेव प्रतिपादितमस्ति। पश्यन्तु भवन्तः भाष्ये, एवमेव कैयटेन प्रतिपादितमस्ति। दीक्षितस्तकैयटकैयटानुयायी इति दीक्षितस्यापि अयमेव अभिप्रायः इति वक्तव्यम्। तदनु नागेशभट्टानां च अभिप्रायः कः इति चेत् वस्तुतस्तु द्रोणो व्रीहिः इति न उदाहरणं। द्रोणो व्रीहिः इति प्रयोगस्तु सिंहो माणवकः इति वत् निरूपणीयः। द्रोणः इत्यत्रापि प्रातिपदिकार्थे प्रथमा, व्रीहिः इत्यत्रापि द्रोणः इत्यत्र कस्मिन् अर्थे प्रथमा इति उच्यते। केवलं द्रोणः इति यदस्ति तत्र तदेव उदाहरणं परिमाणमात्रस्य। तत्र परिमाणमात्रे प्रथमा द्रोणः इति। द्रोणः खारी आढकम् इति भाष्यकारैः उदाहरितमस्ति। भाष्यकारैः द्रोणो व्रीहिः इति न उदाहरितं। भाष्यकारैः यदि उक्तं तर्हि तत् प्रमाणं भवति। परन्तु भाष्यकारैः यदि द्रोणो व्रीहिः इत्यत्र विद्यमानद्रोणः इत्येव उदाहरणं स्यात् तर्हि भाष्यकारैः द्रोणो व्रीहिः इत्येव वक्तव्यमासीत्, परन्तु तथा नोक्तं भाष्यकारैः। इदानीं दीक्षितमतेपि इदं ज्ञातव्यं, केवलं द्रोणः इति उच्यमाने तु दीक्षितस्य मते प्रातिपदिकार्थे प्रथमा इति भवति। दीक्षितमस्य द्रोणो व्रीहिः इत्येतत् घटक द्रोणशब्दात् या प्रथमा वर्तते सा परिमाणमात्रे इति अवगन्तव्यं। नागेशभट्टानां मते तु द्रोणः इत्यत्र प्रथमा परिमाणमात्रे इति अवगन्तव्यं। कुतः इति चेत् भाष्यकारैः तथैव उदाहृतत्वात्। भाष्यकारैः उदाहरणं परिमाणग्रहणस्य द्रोणः, खारी, आढकम् इत्येव उक्तमस्ति। तर्हि द्रोणो व्रीहिः इति कथं प्रयोगः इति चेत् तदुक्तं सिंहो माणवकः इति वत्। तत्र सिंहो माणवकः इत्यादौपि प्रथमा कथम् इति चेत् तत्र यदा यतोहि स्वार्थे परिपूर्णं पदमिव अर्थान्तरेण सम्बध्यते, तर्हि पूर्वं द्रोणशब्दस्य संस्कारः क्रियते, अनन्तरं संस्कृतस्यैव तस्य पदस्य अर्थान्तरेण सह अन्वयः इति कृत्वा पूर्वम् अन्तरङ्गा प्रथमा प्रवर्तत एव। अतः इदानीम् अत्र द्रोणस्य व्रीहौ वृत्तित्वम् अस्ति। पश्यन्तु, इदानीं द्रोणशब्दस्य व्रीहौ वृत्तित्वम् अतः अयं लाक्षणिकः प्रयोगः। अत्र कथं प्रातिपदिकार्थे प्रथमा, प्रातिपदिकार्थे वा अथवा परिमाणमात्रे वा, यतोहि द्रोणशब्दस्य यदा व्रीहौ वृत्तित्वं तदानीम् अस्य परिमाणवाचकत्वमपि नास्ति। अतः परिमाणवाचकत्वं नास्ति चेत् कथं प्रथमा इति प्रश्नः भवेत्। प्रश्नः कर्तव्य एव। तर्हि अत्र उत्तरं तु इदम् इति चेत् प्रथमा विभक्तिः अन्तरङ्गा जायते। अन्तरङ्गा इयं विभक्तिः पूर्वमेव उत्पद्यते। अनन्तरं संस्कृतं तत् पदं पदान्तरेण अथवा तस्य पदार्थस्य अर्थान्तरेण सह सम्बन्धः इत्येव वक्तव्यम्। अतः द्रोणो व्रीहिः इति प्रयोगः सिंहो माणवकः इति। सिंहो माणवकः इत्यत्रापि तथैव प्रथमा उपपाद्यते। इयम् उपपत्तिः वैयाकरणसिद्धान्तलघुमञ्जुषायां निरूपिता वर्तते। तत्रापि गत्वा भवन्तः द्रष्टुं शक्नुवन्ति। केवलम् अत्र केवलं दिग्दर्शनमेव कृतं मया। इदं
ज्ञातं न वा मनसि भवेत्। द्रोणोब्रीहि इति इति इदानीं पुनः वदामि। दीक्षितस्य मते द्रोणोब्रीहि इत्येतत् घटकः द्रोणशब्दात् प्रथमा परिमाणमात्रे इत्यस्य उदाहरणं। तर्हि दीक्षितस्य मते द्रोणः इति केवलं द्रोणः इति प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणं। तत्र व्रीहिः इत्यत्र तु प्रातिपदिकार्थमात्रे इत्येव प्रथमा आसीत्। नागेशभट्टानां मते तावत् द्रोणः इत्येव परिमाणमात्रस्य उदाहरणं। द्रोणो व्रीहिः इति प्रयोगः सिंहो माणवगः इति वत् इति। तर्हि एवं सत्यम् इदं सर्वम् अवधार्तव्यम् इति। अनन्तरं लिखितमस्ति तथा अधस्तात् पश्यन्तु। द्रोणादिशब्दानां द्रोणत्वं द्रोणः परिमाणत्वेन परिमाणं च अर्थः। परिमाणत्वेन परिमाणरूपस्य च अर्थस्य लिङ्गवत् प्रातिपदिकार्थत्वाभावात् परिमाणग्रहणम् एवं। परिमाणत्वेन रूपः कश्चन अर्थः अस्ति, तस्य च प्रातिपदिकार्थत्वं नास्ति, विकं प्रातिपदिकार्थपक्षे इति कृत्वा परिमाणग्रहणं कृतं। तथा च द्रोणः खारी आढुकम् इत्यपि भाष्यं। भाष्ये इदमेव उदाहरणं प्रदर्शितमस्ति इति कृत्वा नागेशभट्टानाम् उक्तमेव मतं सम्यक् इति अद्यतनैः वैयाकरणैः अभिगम्यते। अग्रे इदानीं वचनमात्रे प्रथमा इति उच्यते। उदाहरणं तत्र किम् इत्युक्ते एकः द्वौ भावः। अत्र विप्रतिपत्तिः नास्ति। इदानीं सर्वत्रापि विप्रतिपत्तिरासीत्। प्रातिपदिकार्थ लिङ्गपरिमाणवचनमात्रे प्रथमा इत्यत्र विप्रतिमात्रं, परन्तु अस्मिन् विषये इदानीं वचनमात्रे इत्यस्मिन् विषये विप्रतिपत्तिः नास्ति। तत्र उदाहरणम् एकः द्वौ बहवः इति। प्रातिपदिकार्थे प्रथमा कुतः न सिद्ध्यति इति चेत् एकत्वादीनाम् अर्थानाम् उक्तत्वात्। तत् अधस्तात् लिखितमस्ति। इदानीम् उदाहरणं तत्र किं वचनमात्रे इति, वचनं च संख्या इति, संख्यावाचकात् प्रथमा भवेत् इत्यर्थमिदं। परन्तु प्रथमा तत्र इदानीम् एकशब्दात् एकवचनं भवेत्, परन्तु एकशब्देनैव इति कृत्वा एकत्वम् उक्तम् इति कृत्वा न स्यात् इति चेत् अतः वचनग्रहणं कृतं। तद्लिखितमस्ति अत्र। प्रातिपदिकार्थे तु प्रथमा न सिद्ध्यति, एकत्वादीनाम् अर्थानाम् उक्तत्वादेव न सिद्ध्यति इत्युक्ते यद्यपि सम्भवति स्म, परन्तु अर्थः उक्तः इति कृत्वा नत्र न स्यात् इति उक्तार्थानाम् अप्रयोगः इति न्यायात्। अतः च अर्थत्वात् विभक्तिरप्राप्तो, नाम अर्थस्य उक्तत्वात् इति वक्तव्यम् अत्र। अर्थत्वात् इत्युक्ते अर्थस्य उक्तत्वात्, उक्तार्थानाम् इति न, उक्तार्थानाम् अप्रयोगः। उक्तार्थानां भवन्तः लिखन्तु उक्तार्थानाम् इति, उक्तार्थानाम् अप्रयोगः इति न्यायात्। तथा च अत्र विधिवचनार्थं विधिविधानार्थं प्रथमा विधानार्थं वचनग्रहणं कृतं। वचनमपि इदानीं प्रथमा इति उच्यते। इदानीम् एकशब्दात् एकवचनमेव इति कथं, शब्दात् द्विवचनमेव इति कथम्? यतोहि प्रथमा विहिता। एकशब्दात् कदाचित् द्विवचनमपि स्यात् इति चेत् तत्र च उत्तरणम्। अत्रापि अनुवादकविभक्तेरेव न्यायत्वात् एकशब्दात् एकवचनमेव, द्विशब्दात् द्विवचनमेव, बहुशब्दात् बहुवचनमेव इति। यतोहि अनुवादकविभक्तिरेव न्यायः। अनन्वितविभक्त्यपेक्षया अनुवादकविभक्तिरेव न्यायत्वात् एकशब्दात् एकवचनमेव क्रियते, द्विशब्दात् द्विवचनमेव, बहुशब्दात् च बहुवचनमेव इति। तथा च वचनग्रहणस्यापि फलम् उक्तम्। एतावता इदानीं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इत्यस्य तत् समाप्तं। पश्यन्तु, इतः आरभ्य आसीत् एकं द्विकं त्रिकम्, अनन्तरं तत्र पञ्चपक्षाः निरूपिताः, अनन्तरं दीक्षितस्य नागेशस्य मते भेदः कः अस्ति, अभिप्रायः कः अस्ति इत्येव अवगन्तव्यम्। प्रातिपदिकार्थविषये इदं मात्राद्यधिक्ये परिमाणमात्रे वचनमात्रे च इति इदं सर्वम् अवगन्तव्यम्। यदि नावगम्यते तर्हि भवन्तः कमेण्ट् मध्ये प्रष्टुं शक्नुवन्ति, अथवा अहं डिस्क्रिप्शन् मध्ये मम वाट्सप् सङ्ख्यामपि दास्यामि, तत्रापि भवन्तः सम्पर्कं कर्तुम् अर्हन्ति। अस्तु, तर्हि मिलामः पुनः। ओं वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽसि मुनित्रयम्। ओं नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यो नमो वंश ऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः।